ओम ध्याये नित्यं गणेशं परमगुणेशं ध्यानसंस्थं त्रिनेत्रम् एकं देवम् अनेकं परमोच्युतं देवदेव प्रसन्नं तुण्डाद्धनराज्यागण्डोद्गरतमजालोलमुत्ताडजलं श्रीमन्तं विघ्नराजं सकलसुखकरं श्रीगणेशं नमामि। ओम ऐं कैलघरीं क्लीं वसकालरीं सौं हसकालरीं श्रीं ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं हसकालरीं श्रीं गणेशो गणाध्यक्षो गणराज्यो गणप्रियः गणनाथो गणस्वामी गणेशो गणनायकः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं हसकालरीं श्रीं गणमूर्ति गणपति गणत्राता गणञ्जयः गणनाथो गणक्रीडो गणदेवो गणाधिपः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं हसकालरीं श्रीं गणज्येष्ठो गणश्रेष्ठो गणप्रेष्ठो गणाधिराट गणराट गणभक्ताङ्गो गणदेवतम् ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणपति गणस्वरूप गणप्रदः गणप्रियसकः सस्वत् गणप्रियस्वरूप सदा ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणप्रियरतोरथ्यं गणप्रीतिवर्धनः गणमण्डलमध्यस्थो गणकेलीपरायणः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणाग्रणी गणेशानगणेतो गणोच्यः गणयोगणेतो गणधनसेनो गणो ततः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणभीतप्रोदरो गणभीत्या भारगा गणरारोगण प्रोडो गणवर्ता गणप्रभो ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणसेनो गणचिरगणप्रज्ञो गणैकराट गणाग्रजो गणरामाच गणपालनतुत्रः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणचित्गणगर्भस्थो गणप्रवणमानसः गणगरुपरिहर्ता गणो गणनमस्कृतः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणाच्युताङ्घ्रिकुलो गणरक्षणपुरत सदा गणजाता गणगुरु गणप्रणेतप्रः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणागणपतित्राता गणाधिरणोत्तरः गणसेतु गणऋतु गणकेतु गणाग्रहः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणहेतु गणग्राहे गणानुग्रहकारकः गणागणपूर्गणागणवरप्रदः स्वाहा ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणस्तुतो गणप्राणो गणसर्वस्वदायिकः गणबलमूर्तिश्च गणभूति गणेशतः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणसौख्यप्रदाता च गणदुःखप्रणाशनः गणप्रतितरामा च गणाभीष्टकर सदा ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणमान्यो गणख्यातो गणविदो गणोत्तरः गणपालो गणवरगणगौरवनायकः ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणगज्जनसन्तुष्टो गणसज्जनकसदः गणराजो गणश्रीदो गणाभयङ्करक्षणात् ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गणमूर्तां शक्तस्य गणसैन्यपुरस्परः गुणादितो गुणमयो गुणत्रयविभागकुरुतो ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं सकलारीं श्रीं गुणे गुणा गुरुदेवगुणसारे गुणप्रियः गुणपूर्णो गुणाम्बितो गुणपूर्णतो ओम ऐं ह्रीं क्लीं भोर्भुवस्वाहां दत्तपत्रुडेन्यमर्गो देवश्चिदिमहे दियो योनः प्रचोदयात् ओम ऐं कैलरीं क्लीं वसकालरीं सौं
सकलारिं त्रीं गुणा गुणगुण शरीरो गुणमण्डितः गुणस्रष्टा गुणेशारो गुणेशादो गुणेश्वरः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं ग्लीं सकलरिं सौः सकलारिं त्रीं गुणस्रष्टा जगत्सङ्गो गुणसङ्गो गुणैकराट् गुणपुरुषो गुणभो गुणे कुरतजरातिरः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणप्रमसन्तुष्टो निहरपदाङ्कः गुणैकपूर्गणश्रेष्ठो गणज्येष्ठो गणप्रभो ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणसम्पूज्य गुणकेरन्दनः सदा गुणप्रणयवान् गौणप्रकृति गुणपाञ्जनम् ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलारिं त्रीं गुणप्रणतपादां योगगीतो गुणोत्सवः गुणवान् गुणसम्पन्नो गुणः नन्दितमानसः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणसञ्चार चित्रगुणसञ्चय सुन्दरः गुणगौरव गुणाधारो गुणसंहृतचेतनः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणात् गुणपूर्णचिमुणाग्रजगुणपारदृक्व गुणप्रचारे गुणेत् गुणागुणवेकृतो ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणागुणगुणप्रणवर्तनः गुणगोडचिरो गौणसर्वसंसारज्येष्ठतः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणदक्षिणसमार्थो गुणलक्षणतत्त्वनित्यो गुणहारे गुणकरो गुणसङ्गसकसदा ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणसंस्कृतं सारगुणतत्त्ववेचकः गुणगर्भधरो गौणसुखदगदयो गुणः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणाधीशो गुणविष्णुनाथः गुणगौरव दाता च गुणदाता गुणप्रदाः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणात् गुणसम्बन्धो गुणात् गुणबान्धवं गुणहुणज्यो गुणस्थायी गुणदायी गुणोत्कटः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणचक्रधरो गुणावतारो गुणबान्धवः गुणबन्धु गुणप्राज्ञो गुणालयः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणदाता गुणप्राणो गुणगोपो गुणाश्रियः गुणयायि गुणदायि गुणभो गुणपालकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणावृततनुगौणो गीर्वाणो गुणगौरवः गुणवत्पूजितो गुणवत्प्रीतिदायकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणवत्कीर्तिकृतिश्च गुणवत्तरतसमृद्धः गुणवत्परतोनित्यं गुणवत्प्रीतिपालकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणवत्गुणसन्तुष्टो गुणवत्तरजतस्वाहा गुणवत्तरक्षणपरो गुणवत्प्रणयप्रियः स्वाहा ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणवत्चक्रसञ्चारो गुणवत्कीर्तिवर्धनः गुणवत्गुणचित्तस्व गुणवत्गुणरक्षकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणवत्पोषणकरो गुणवत्सिद्धरुसुन्दरः गुणवत्सिद्धदाता च गुणवत्गौरवप्रदः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणवत्प्रणस्पन्दो गुणवत्गुणभूषणः गुणवत्घनवद्भिस्ते विनाशकरणक्षमः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकलरिं सौः सकलरिं त्रीं गुणस्ततो गुणगुज्यो प्रणयामधुरस्वरः गजो गणपति गजति विशारदः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वाहं तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
धियो यो नः प्रचोदयात् ॐ ऐं ऐं क्लीं सकरणीं सौः सकरणीं श्रीं गजाश्चोगिजगन्नोदः गजराजो गजाननः गजरोपधरो गजितोत्तरध्वनिः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गजाधीशो गजाधारो गजासुरयोत्तरः गजदन्तो गजवरो गजकुम्भः गजध्वनिः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गजमायो गजमयो गजश्रीं गजगज्जतः गजावजरो नित्यं गजपुष्टप्रदायकः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गजोत्पदे गजत्राता गजहेद गजादुभा गजमुख्यो गजकुलप्रवरो गजदैत्यः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गजगेतु गजाज्यक्षो गजसेतु गजात्प्रतिः गजमुञ्जो गजप्राणो गजसेव्यो गजप्रभो ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गजमत्तो गजेसारो गजेशो गजमुङ्गवः गजदन्तधरो गजान्मधुवः गजवेशभृतो ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गजच्छन्नो गजाग्रस्तो गजाजि गजाजयः गजराड् गजतस्थो गजगञ्जमञ्जकः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गजतो यतदैत्यासुरगच्छत्रादुष्णुवः धाराग्नो कारकुशलो कारतत्त्ववेचकः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गानस्रागे गानरसो गानज्ञानपरायणः गानगमाज्ञो गानाङ्गो गानप्रवणचेतनः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलाहरीं श्रीं गानकुट्गानचित्रो गानविद्याविशारदः गानध्येयो गणकव्यो गानध्यानपरायणः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गानभूर्गानशीलस्य गानशालेगतश्रवः गानविज्ञानसम्पन्नो गानश्रवणारसः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गानयित्तो गानभया गानप्रणयमाण सदा गानध्याता गानबुद्धि गानोत्सगमनः पुनः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गानोत्सवो गानभूमि गानसिंहो गुणोत्सवः गानाङ्गज्ञानवानवान् गानवानवान् गानवेसरः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गानोत्प्रणयो गानसमुद्रो गानभूष्णः गानसिन्धुः गानवरो गानप्राणो गणाश्रयः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गानैकपूर्गानमुष्टो गानचिष्टो गणैकदुःखो गानमत्तो गानरुचि गानमद्गानमत्प्रियः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गानान्तरात्मा गानाढ्यो गानप्रासुरसुधा गानमाया गानधरो गानविद्याविशोधकः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गानायितात्मनो गानेन्द्रो गाननिरुगतिप्रियः गानाधीशो गानलयो गानधारो गतीश्वरः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गानवन्मानधो गानभूति गानैकभूतवान् गानदानततो गानदानदानविमोहितः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गुरुधरश्रेणी गुरुतत्पार्थदर्शनः गुरुसुतो गुरुगुणो गुरुमाय गुरुप्रियः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकलानिं त्रीं गुरुकीर्ति गुरुविजयो गुरुभट्टः गुरुप्रभो गुरुलक्षणसम्पन्नो गुरुद्रोः पराङ्मुखः ॐ ऐं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं सकरणीं सौः सकरणीं त्रीं गुरुविद्या गुरुप्राणो गुरुभावलोच्यः
गुरुदैत्य प्राणहारो गुरुदैत्यापहरकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुगर्वरोगिजप्रवरो गुरुतत्पः गुरुगौरो दाता च गुरुभिक्यापहरकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुसुन्दो गुरुस्कन्दो गुरुजेन्द्रप्रदः गुरुभावो गुरुगुणो गुरुश्री गुरुगणोत्तो ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुरो गुरुपीनां सुगुरुप्रणीलालसः गुरुमुख्यो गुरुकुलस्थायी गुरुकुलसुधा ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुसंसेव्यत्ताय गुरुमानप्रदायिका गुरुधर्मसदाराध्यो गुरुधर्मनिकेतनः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुदैत्यो गुरुक्षेत्रगुरुसैन्यो गुरुजिदेः गुरुधर्माग्रगण्यो गुरुधर्मतुरन्धरः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गरिष्ठो गुरुसन्तापसमो गुरुपूजितः गुरुधर्माधरो गुरुधर्माधारो गदापः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुशास्त्रविचारकुलो गुरुशास्त्रकृतोद्यमः गुरुशास्त्रार्थधरणियो गुरुशास्त्रालयसदस्व ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुमन्त्रो गुरुश्रेष्ठो गुरुमन्त्रप्रदः गुरुश्रीगमोत्तमः प्रायश्चित्तनिवारकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुसंसारसुखदो गुरुसंसारदुःखभक्तो गुरुश्रगः परो गौरवाणकटावतं समृतो ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुप्रसन्नमूर्तिश्च गुरुशापमोचकः गुरुकान्तिः गुरुमयो गुरुशासनपालकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुतन्त्रो गुरुप्राज्ञो गुरुभो गुरुदैवतं गुरुविक्रमसञ्चारो गुरुविक्रमः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुक्रमो गुरुप्रेष्ठो गुरुभागण्डकः गुरुगच्छनसम्पन्नो ब्रह्माण्डो गुरुगच्छतः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गुरुपुत्रपरिसको गुरुपुत्रभयापः गुरुपुत्रवरत्राता गुरुपुत्रवरप्रदः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुपुत्रार्थसमो गुरुपुत्रार्थनाथः गुरुपुत्रप्राणदाता गुरुभक्तिपरायणः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गुरुविज्ञानभो गौरवाणवरप्रदः गौरवाणसुतो गौरवाणत्रासापारकः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गौरवाणप्रियो गौरवाणगौरवर्धनः गौरवाणवरत्राता गौरवाणसखसदा ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गौरवाणप्रभो गौरवाणविधिप्रणासनः गौरी तेजसमुत्पन्नो गौरी हृदयनन्दनः ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलरीं त्रीं गौरी स्तनन्दयो गौरी मनोवाञ्छितसिद्धिप्रदो गौरो गौरगुणो गौरप्रकाशो गौरभैरवः स्वाहा ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गौरी स्तनन्दयो गौरी प्रियपुत्रो गदाधरः गौरी वरप्रदो गौरी प्रणयो गौरसचिवहे ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं कैलरीं क्लीं वत्सकरणीं सौः सकलां त्रीं गौरी गणेश्वरो गौरी प्रणो गौरवांसः गौरात्मा गौरकीर्तिश्च गौरभावो गणेशतदृको ॐ ऐं ह्रीं क्लीं भूर्भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि
धियो यो नः प्रचोदयात् ॐ ऐं क्लीं क्लीं मत्सकरणीं सौः सकलारीं त्रीं गोधूमो गोधूमीनादो गोधूमी प्रणवनमः गोधूमा विष्णुप्रदो गोधूमा वैदायिकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलारीं त्रीं गोधूमो प्रणयप्रभो गोधूमा श्रमदुःखः गोधूमी तीर्थसञ्चारी गोधूमी तीर्थनायिकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलारीं त्रीं गोधूमात् गोधूमात् गोपाल प्रीतरसनः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोपाल गोगणादिशो गोकस्मरणवर्तकः गोसहस्रो गोपरो गोपगोपी सुखापः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोवर्धनो गोपगोपो गोकुलवर्धनः गोचरो गोचराध्यक्षो गोचर प्रीतिवृत्ति कुरुतो ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोमे गोगश्रोत्रदा गोसन्तापनिवर्तकः गोष्ठो गोष्ठा श्रियो गोष्ठपति गोधनवर्धनः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोष्ठप्रियो गोष्ठमयो गोष्ठामयवर्तकः गोलोको गोलोको गोवृत्पर्ता गोसुखापः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोदुद्गणप्रेष्ठो गोदत्ता गोमयी प्रिया गोत्रं गोत्रपति गोत्रप्रभु गोत्रभयापः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रवृत्तिकरो गोत्रप्रियो गोत्रार्तिरसनः गोत्रधारवरो गोत्रप्रवरो गोत्रदैवतं ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रविख्यातिरमज गोत्री गोत्रप्रपाकः गोत्रसेतु गोत्रकेतु गोरहेतु गतक्रमः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रत्राणकरो गोत्रपति गोत्रेषु पूजितः गोत्रभिः गोत्रविदाता गोत्रभिः वरदायिकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रभिः पूजितपदो गोत्रभिः शत्रुसूदनः गोत्रभिः प्रीतानित्यं गोत्रभिः गोत्रपालकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रभिः केतुजर्तो गोत्रभिः राजरक्षिणः गोत्रभिः चेदातज गोत्रभिः प्रणयसदस्वाहा ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रभिः बेलिङ्गत्ता गोत्रभिः आनन्ददायकः गोत्रभिः गोपनपरो गोत्रभिः सैन्यनायकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं गोत्रादिप्रियो गोत्रपुत्रिपुत्रो गिरिप्रियः ग्रन्थाङ्ग्यो ग्रन्थकुरुद्ग्रन्थग्रन्थादिग्रन्थविग्रहः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं ग्रन्थादिग्रन्थसञ्चारो ग्रन्थश्रवणलोलभः ग्रन्थादिक्रियो ग्रन्थप्रियो ग्रन्थार्थतत्त्वविद्दो ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं ग्रन्थसंशय हिन्द्यति ग्रन्थवक्ता ग्रहः ग्रहणी ग्रन्थङ्गीति गणो ग्रन्थगीतो ग्रन्थादिपूजितः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं ग्रन्थारम्भस्ततो ग्रन्थग्राही ग्रन्थार्थभारतभू ग्रन्थकुरुद्ग्रन्थविज्ञानो ग्रन्थसन्दर्भस्वतकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं ग्रन्थकुरुत्पूजितपदो ग्रन्थकरो ग्रन्थपारायणः ग्रन्थपारायणपरो ग्रन्थसन्देहभञ्जकः ॐ ऐं क्लीं भोर्भुवः स्वां तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ॐ ऐं क्लीं मत्सकरणीं सौः सकलाहरीं त्रीं ग्रन्थकृत्वरधाता ग्रन्थकृत्वन्दितः सदा ग्रन्थाङ् प्रक्तो ग्रन्थाङ्ग्यो
गिरन्दानुग्रहदायिका ओम ऐं ह्रीं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं ग्रन्थान्तरात्मा ग्रन्थान्तपण्डितो ग्रन्थसौहृदः ग्रन्थपारङ्गमो ग्रन्थगुणविग्रन्थग्रहः स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं ग्रन्थसेतु ग्रन्थहेतु ग्रन्थकेतु ग्रहः ग्रन्थभुजो ग्रन्थगयो ग्रन्थग्रन्थलाल स्वाहा ओम ऐं ह्रीं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं ग्रन्थभूमि ग्रहश्रेष्ठो ग्रहेतु ग्रहश्रियः ग्रन्थकारो ग्रन्थकारमञ्जो ग्रन्थप्रसारकः ओम ऐं ह्रीं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं ग्रन्थसर्वज्ञो ग्रन्थाङ्गो ग्रन्थप्रणनिवारकः ग्रन्थप्रणसर्वाङ्गो ग्रन्थप्रणेतप्रः ओम ऐं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं गीतं गीतिनो गीतकीर्ति गीतविशारदा गीतवत्प्रियासा गीतप्रणयो गीतसंचरः ओम ऐं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं गीतप्रसन्नो गीतात्मा गीतलोलो गीतसुरः गीताश्रयो गीततत्त्वार्थकोविदः ओम ऐं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं गीतं श्रीं गीतसङ्गीतशास्त्रः गीतार्थज्ञो गीतातत्त्वं गीताश्रियः ओम ऐं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः सकलह्रीं श्रीं गीतासारथिगीतविक्रमणः गीतासिक्तो गीतगणो गीताविगीतसंचरः ओम ऐं क्लीं भूर्भुवः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात् ओम ऐं क्लीं सकलह्रीं सौः